भुजङ्गैः कण्ठे कालाकप्रदा चण्डकोदण्डहस्ताः त्रयक्षारुद्राक्षभूषाः प्रणतभयहराः शाम्भवा मूर्तिभेदा रुद्राश्रीरुद्रसूक्तप्रकटितभगवानः प्रयच्छन्तु सौख्यम् कैलासशिखरे रम्ये शङ्करस्य शिवालये देवतास्तत्र मोदन्ते तन्मे मनः शिवसङ्कल्पमस्तु शुद्धस्फटिकसङ्काशम् शुद्धविद्याप्रदायकम् शुद्धम् पूर्णम् चिदानन्दम् सदाय शिवमहं भजे। ॐ शञ्च मे मयश्च मे प्रियञ्च मे नुकापश्च मे कापश्च मे सौमनसश्च मे भद्रञ्च मे श्रेयश्च मे वस्यश्च मे यशश्च मे भगश्च मे द्रविणञ्च मे यन्ताच मे धर्ताच मे क्षेमश्च मे धृतिश्च मे विश्वञ्च मे महश्च मे संविच्च मे ज्ञात्रञ्च मे सोश्च मे प्रसोश्च मे सीरञ्च मे लयश्च मरतञ्च मे मृतञ्च मे यक्ष्मञ्च मे नामयच्च मे जीवातुश्च मे दीर्घायुत्वञ्च मे मित्रञ्च मे भयञ्च मे सुखञ्च मे शयनञ्च मे सोषा च मे सुदिनञ्च मे इडादेवहोर्मनुर्यज्ञनेर्बृहस्पतिरुक्था मदानिशगुंस यद्विश्वे देवाः सोक्तवाचः पृथिवीमातर्माहि गुंसेर्मधुमनिष्ये मधुजनिष्ये मधुवक्ष्यामि मधुमदिष्यामि मधुमतीम् देवेभ्यो वाचमुद्यासगुं श्रोषेण्याम् मनुष्येभ्यस्तम् मा देवा अवन्तु शोभायै पितरो नुमदन्तु ॐ शान्तिः शान्तिः शान्तिः। ॐ नमो भगवते रुद्राय ॐ नमस्ते रुद्रमन्यव उदोदैषवे नमः नमस्ते अस्तु धन्वने बाहुभ्यामुदते नमः जात इषः शिवतमा शिवम् बभूव ते धनुः शिवाशरव्या यातवदया नो रुद्रपणया याते रुद्रशिवा तनोरघोरा पापनाशिनी तया नस्तनुवाशन्तमया गिरिशन्ताभिचाकशीः यामिषङ्गिरिशन्तहस्ते बिभर्षस्तवे शिवाङ्गिरित्रताङ्कुरमाहि गुंसेः पुरुषम् जगत् शिवेन वचसा त्वा गिरिशाच्छावदामसे यथा नः सर्वमिज्जगदक्ष्मगुं सुमना असत् अध्यवोचदधिवक्ता प्रथमो दैव्याभिषक अहेकश्च सर्वान् जम्भयन् सर्वाश्च यातु धान्यः